सर्वेभ्यः नमस्कारः। अहम् अनूपकुमार पाण्डेयः, शिक्षासंकायः, केन्द्रीयसंस्कृतविश्वविद्यालयः। अद्य वयं शिक्षणस्य उद्देश्यानि, शिक्षणानां स्तराश्च इत्यस्मिन् सन्दर्भे परिचर्चां करिष्यामः। मित्राणि, विगतकक्षाभ्यः वयं शिक्षाशास्त्री प्रथमवर्षस्य शैक्षिकप्रविधि इत्याख्यस्य प्रपत्रस्य विविधबिन्दूनां सन्दर्भे परिचर्चां कुर्मः। अस्यामेव शृङ्खलायाम् अद्यतनव्याख्याने अहं भवतां समेषां पुनरेकवारं स्वागतं करोमि। मित्राणि, शिक्षणस्य उद्देश्यानि इति शब्दश्रवणमात्रेण शिक्षणं तु पृथक्, केवलम् उद्देश्यश्रवणमात्रेण प्रथमतया अस्माकं मनसि जिज्ञासा समायाति यत् उद्देश्यं नाम किम्। तर्हि अस्माभिः अवधेयं यत् प्रत्येकं मानवस्य, प्रत्येकं व्यक्तेः, प्रत्येकं समूहस्य, प्रत्येकं समाजस्य च किमपि लक्ष्यं भवति। लक्ष्यं विना वस्तुतः जीवनस्य कल्पना एव नैव कर्तुं शक्यते। न तु मानवस्य जीवनस्य कल्पना, न वा समूहस्य, समाजस्य च अवस्थितेः कल्पना कर्तुं शक्यते। अतः लक्ष्यस्य अनुगुणं लघु लघु अंशेषु क्रमशः सोपानक्रमेण समागच्छन्ति उद्देश्यानि। लक्ष्यस्य प्राप्तिनिमित्तम् अस्माभिः स्वजीवने लघु लघु उद्देश्यानां निर्धारणं क्रियते। तेषाम् उद्देश्यानां पूर्तेः अनन्तरं जीवनस्य लक्ष्यस्यापि पूर्तिः स्वयमेव भवति। अतः उद्देश्यानि लक्ष्यानुगुणानि एव भवन्ति इति अस्माभिः ध्येयम्। अधुना ज्ञेयं यत् उद्देश्यानि प्रायशः द्विविधानि भवन्ति: वैयक्तिकोद्देश्यानि, सामूहिकोद्देश्यानि च। यदि एकस्य व्यक्तेः सन्दर्भे परिचर्चा क्रियते चेत् प्रत्येकं व्यक्तेः जीवनस्य किमपि लक्ष्यं भवति मुख्यं। तस्य लक्ष्यानुगुणं सः वैयक्तिकानि उद्देश्यानि निर्धारयति। वैयक्तिकोद्देश्यानां पूर्तिः केवलं तस्य जीवनलक्ष्यस्य प्राप्त्यर्थं भवति। तत्रैव तस्य व्यक्तेः यत् सामाजिकं लक्ष्यं भवति, यत् सामूहिकं लक्ष्यं भवति, तदनुकूलानि उद्देश्यानि अपि व्यक्तेः पृथक् पृथक् भवन्ति। अर्थात् सामाजिकोद्देश्यानि पृथक् पृथक् भवन्ति। व्यक्तेः आचरणव्यवहाराः वस्तुतः समाजे एव अस्माभिः द्रष्टुं शक्यते। अतः वैयक्तिकोद्देश्यानां पूर्तौ यदि कश्चन किमपि एकम् उद्देश्यं सामाजिकलक्ष्यानुगुणं न वर्तते, समाजस्य अवस्थितेः अनुगुणं न वर्तते, समाजस्य आचरणव्यवहारस्य अनुरूपं न वर्तते चेत् वैयक्तिकोद्देश्ये अपि परिवर्तनं करणीयं भवति। अतः द्विविधानि उद्देश्यानि भवन्ति। प्रथमतया वैयक्तिकानि, वैयक्तिकहितनिमित्तम् एतानि उद्देश्यानि भवन्ति। अपरत्र सामाजिकानि, समाजस्य हितं विचार्य एव वैयक्तिककार्यक्रमाणां समायोजनं क्रियते यदि सामाजिकोद्देश्यानां अवधानं दीयते चेत्। अधुना इदमपि ज्ञेयं यत् वैयक्तिकानि उद्देश्यानि व्यक्तेः अपि भवितुमर्हन्ति, कस्यापि संस्थायाः, कस्यापि समूहस्य, कस्यापि समाजस्य अपि भवितुम् अर्हति। अतः समाजस्य यद् उद्देश्यं भवति तद् उद्देश्यं, संस्थायाः यद् उद्देश्यं भवति तदुद्देश्यं व्यक्तेः उद्देश्यात् पृथक् भवति। यतोहि समाजस्य उद्देश्यानि न केवलं वैयक्तिकानि भवन्ति, अपितु सामाजिकानि भवन्ति अथवा सामूहिकानि भवन्ति। समाजस्य उद्देश्यं भवति सम्पूर्णस्यापि समाजस्य हितचिन्तनं, सम्पूर्णस्यापि समाजस्य उन्नतिनिमित्तम्
एतादृशानि उद्देश्यानि निर्धार्यन्ते। अतः शिक्षणस्य उद्देश्य संदर्भे यदि परिचर्चा क्रियते चेत् शिक्षणस्यापि उद्देश्यानि सामाजिकानि उद्देश्यानि सन्ति। समाजेन उद्देश्यानां निर्धारणं क्रियते। समाजस्य संस्कृतिः यदा परिवर्तिता भवति, संस्कृतौ यदि परिष्कारः समायाति, वयं पश्यामः अस्माकं पूर्वजाः यथा आचारव्यवहारं कुर्वन्ति स्म तथा अस्माभिः न क्रियते। अस्माकं अग्रे या आगच्छति परम्परा, सा परम्परा अपि अस्मदनुरूपा एव भवेत् इति वक्तुं न शक्यते। अतः संस्कृतौ प्रतिनित्यं परिवर्तनं जायते, परिष्कारः जायते। परिष्कारः संस्कृतौ यदा भवति तर्हि समाजस्य उद्देश्यानि अपि परिवर्तितानि भवन्ति। सभ्यता यदि परिवर्तिता भवति चेत् सभ्यतायाः अनुरूपमेव समाजस्य उद्देश्यानि भवन्ति। अतः वक्तुं शक्यते समाजस्य यादृशं दर्शनं भवति तादृशम् एव शिक्षणस्य उद्देश्यं सः समाजः निर्धारयति। यथा समाजाय एकः उत्तमः चिकित्सकः अपेक्षते चेत् तदनुकूलं चिकित्सकः कीदृशः भवेत् इत्यादिकं समाजस्य उद्देश्यं वर्तते। एकः उत्तमः शिक्षकः भवेत्, एकः उत्तमः अभियन्ता भवेत्, एकः उत्तमः अध्यापकः भवेत्, एकः उत्तमः अन्यः विविधकर्मणि कुशलः जनः भवेत् इति, योग्यः नागरिकः भवेत्। तदनुकूलं समाजः उद्देश्यं निर्धारयति, यतोहि समाजस्य कृते सर्वेषामपि समाना आवश्यकता वर्तते। पुनः शिक्षणम् एतेषां शिक्षकत्वेन यदि भाव्यं केनापि चेत् तेन किम् अध्ययनं करणीयं, कीदृशं तेन प्रशिक्षणं प्राप्तव्यम् इत्यादिकं विचिन्त्य सुयोग्यनागरिकाणां निर्माणं करोति। चिकित्सकेन केनापि भाव्यं चेत् तेन किम् अध्ययनं करणीयं, कस्मिन् कर्मणि कुशलता प्राप्तव्या, कीदृशः प्रयोगः करणीयः इत्येतेषु अंशेषु सम्यक् विचार्य शिक्षणम् आत्मनः प्रतिक्रियां व्यनक्ति। इत्थम् अस्माभिः अद्य शिक्षणस्य उद्देश्यानां विषये पुनः शिक्षणस्य स्तराणां विषये परिचर्चा करिष्यते। स्तराः इत्युक्ते सामान्यतः वयं जानीमः एव यत् शिक्षणस्य सर्वेषां छात्राणां मानसिकस्तराः समानाः न भवन्ति। अतः यदि मानसिकस्तराः समानाः न सन्ति चेत् शिक्षणपद्धतिरपि समाना न भविष्यति। फलतः प्राथमिककक्षासु अध्यापनार्थं स्मरणात्मिका या पद्धतिः भवति सा अनुसृयते, तस्याः पद्धत्याः आश्रयणं क्रियते। पुनः माध्यमिकस्तरे अवबोधात्मिका पद्धतिः, पुनः उच्चस्तरे चिन्तनात्मिका पद्धतिः। अतः त्रिषु स्तरेषु शिक्षणस्य स्तरमपि पृथक् पृथक् भवति, स्मृतिस्तरः, अवबोधस्तरः, चिन्तनस्तरः इत्येतेषु सन्दर्भेषु अद्य अस्माभिः परिचर्चा करिष्यते। अत्र सर्वप्रथमं वयम् उद्देश्यानि पश्यामः। उद्देश्यं नाम किमिति। मित्राणि, शिक्षणस्य सामान्योद्देश्यं वर्तते अधिगमकर्तृभ्यः अधिगन्तृभ्यश्च निर्धारितानां विषयाणां ज्ञानप्रदानम् इति सामान्यम् उद्देश्यं वर्तते शिक्षणस्य। किम्? अधिगमकर्तृणः ये सन्ति अर्थात् छात्राः, तेभ्यः अधिगन्तृभ्यः निर्धारितानां विषयाणां ज्ञानप्रदानमेव शिक्षणस्य सामान्यम् उद्देश्यं वर्तते। अस्यां प्रक्रियायां शिक्षणस्य लक्ष्यं भवति सामाजिकैः निर्धारितानाम् उद्देश्यानां सम्प्राप्तौ छात्रेभ्यः साहाय्यप्रदानम्। अत्र अस्माभिः ज्ञेयं यत् समाजस्य यथा यथा स्थितिः परिवर्तिता भवति, समाजस्य यथा यथा संस्कृतिः अग्रसरिता भवति, समाजस्य सभ्यता यथा यथा परिवर्तिता भवति, तथा तथा तत्कालिकसमाजस्य उद्देश्यानि अपि परिवर्तितानि भवन्ति। अतः सामाजिकैः निर्धारितानाम् उद्देश्यानां सम्प्राप्तौ छात्राणां साहाय्यप्रदानमेव शिक्षणस्य सामान्यम् उद्देश्यं वर्तते। किन्तु यदि विस्तृतरूपेण पश्यामः चेत् शिक्षणस्य उद्देश्यानां विभाजनं द्विधा भवितुम् अर्हति। प्रथमतया शैक्षिकोद्देश्यानि, आङ्ग्लभाषायाम् एजुकेशनल ऑब्जेक्टिव्स इति कथ्यते। शैक्षिकोद्देश्यानि अर्थात्
सामान्यतः शिक्षायाः यानि उद्देश्यानि भवन्ति तानि उद्देश्यानि शैक्षिकोद्देश्यानि भवन्ति। एतादृशानाम् उद्देश्यानां निर्धारणं समाजः करोति, न तु केवलं शिक्षकः अथवा न तु केवलं पाठ्यक्रमान्तर्गताः जनाः एव शैक्षिकोद्देश्यानां निर्धारणं कुर्वन्ति। यथा समाजस्य अपेक्षा वर्तते यत् समाजे योग्यः चिकित्सकः भवेत्, समाजे योग्यः शिक्षकः भवेत्, समाजे योग्यः अभियन्ता भवेत्, समाजे योग्यः तत्तत् व्यवसाययुक्ताः तत्तत् व्यावसायिककौशलेषु कुशलाः जनाः भवेयुः। अतः समाजः तदनुरूपम् उद्देश्यं शिक्षायाः निर्धारयति। एतेषाम् उद्देश्यानां निर्धारणे समाजस्य दार्शनिकी परम्परा, समाजस्य विचारपरम्परा, समाजस्य आवश्यकताः, समाजस्य या भाविषिकयोजनाः भवन्ति, एतेषां सन्दर्भाणां साहाय्यं स्वीक्रियते शैक्षिकोद्देश्यानां निर्धारणे। शैक्षिकोद्देश्यानां निर्धारकाः प्रायशः उत्कृष्टाः शिक्षाशास्त्रिणः, दार्शनिकाः, सामाजिकचिन्तकाः तथा समाजेषु कार्यरताः सामाजिकाः भवन्ति। अपरत्र द्वितीयम् उद्देश्यं भवति शिक्षणगतोद्देश्य द्वितीय उद्देश्यानि भवन्ति शिक्षणगतोद्देश्यानि। आङ्ग्लभाषायां टीचिंग ऑब्जेक्टिव्स इति कथ्यते। शिक्षणगतोद्देश्यानां निर्धारणं क्रमे ये जनाः संश्लिष्टाः सन्ति तैः एव क्रियते। अर्थात् समाजेन निर्धारितं यत् समाजाय योग्यः चिकित्सकः भवेत्। तन्निमित्तम् अधुना चिकित्साशास्त्रे कार्यं कुर्वन्तः अध्यापकाः, प्रशासकाः, शिक्षकाः, चिन्तकाश्च सम्मिल्य तदनुकूलं शिक्षणोगतोद्देश्यानां निर्धारणं कुर्वन्ति। अर्थात् योग्यः चिकित्सकः भवेत्, तन्निमित्तं पाठ्यक्रमः कीदृशः भवेत्, तस्मिन् पाठ्यक्रमे के विषयाः भवेयुः, तेषां विषयाणां स्वरूपं कीदृशं भवेत्, कियत् परिमितं सैद्धान्तिकं भवेत्, कियच्च प्रायोगिकम्। एतेषां सर्वेषाम् अंशानाम् आधारेण शैक्षिकप्रक्रियायां संलग्नाः जनाः शिक्षणगतोद्देश्यानां निर्धारणं कुर्वन्ति। इत्थम् अस्माभिः स्पष्टतया ज्ञातव्यं यत् उद्देश्यानि द्विविधानि सञ्जातानि, शैक्षिकोद्देश्यानि पुनः शिक्षणगतोद्देश्यानि इति स्पष्टतया अस्माभिः ज्ञेयम्। अधुना शिक्षणस्य उद्देश्यानि वस्तुतः केनापि शिक्षाशास्त्रिणा तथा न निर्धारितं यानि उद्देश्यानि सर्वमान्यानि भवेयुः। किमर्थं? यतोहि बहवः विचारकाः सन्ति, सर्वेषामपि विचाराः उत्तमाः आवश्यकतानुसारं। सर्वेपि जनाः, सर्वेपि मानवाः, सर्वेपि विचारकाः समानाः न सन्ति। पुनः सर्वेषाम् आवश्यकता अपि समाना न वर्तते। सर्वेषां जीवने समस्याः अपि समानाः न समागताः। फलतः तेषां उद्देश्यानां निर्धारणस्य या प्रकृतिः वर्तते, या प्रक्रिया वर्तते, सापि समाना न वर्तते। अतएव सर्वमान्यानि शिक्षणस्य उद्देश्यानि न सन्ति। तथापि वस्तुतः ब्लूम महोदयेन कानिचन उद्देश्यानि निर्धारितानि सन्ति शिक्षणस्य, येषाम् उद्देश्यानाम् अधुना शैक्षिकशास्त्रे, शिक्षाशास्त्रे च अनुप्रयोगः दृश्यते। तानि उद्देश्यानि कानि, तान् पश्यामः क्रमशः। मित्राणि, वस्तुतः ब्लूम महोदयेन त्रिधा उद्देश्यानां विभाजनं निर्धारणं च कृतं वर्तते। ज्ञानात्मकोद्देश्यानि, भावात्मकोद्देश्यानि, पुनः क्रियात्मकोद्देश्यानि अथवा मनोगत्यात्मकोद्देश्यानि। एतेषां क्रियात्मकोद्देश्यानां, क्रियात्मकपक्षाणां च आधारेण वस्तुतः प्रयोगात्मकोद्देश्यानां, कौशलात्मकोद्देश्यानां, अभिरुच्यात्मकोद्देश्यानां, अभिवृत्त्यात्मकोद्देश्यानां च निर्धारणं भवति। अर्थात् ज्ञानात्मक पक्षेभ्यः ज्ञानात्मकोद्देश्यानां निर्धारणं भवति, भावात्मक पक्षेभ्यः ग्रहणात्मकोद्देश्यानां निर्धारणं भवति, पुनः क्रियात्मक पक्षेभ्यः क्रियाशीलताधारितानाम् उद्देश्यानां निर्धारणं भवति। ज्ञानात्मक पक्षेषु ये अंशाः समागच्छन्ति ते सन्ति ज्ञानं,
अवबोधः, प्रयोगः, विश्लेषणं, संश्लेषणं, मूल्यांकनं च। अर्थात ज्ञानात्मकोद्देश्यानां निर्धारण प्रसंगे अस्माभिः अवधेयं यत् पाठ्यवस्तुनः ज्ञानाधारिताः विषयाः समागच्छेयुः, पुनः तेषाम् अवबोधः भवेत्, प्रकृतिप्रत्ययानां स्पष्टता भवेत्, पुनः प्रयोगसामर्थ्यं छात्रेषु समागच्छेत्, अनन्तरं विश्लेषणशक्तिः समागच्छेत्, पुनः संश्लेषणशक्तिः समागच्छेत्, अनन्तरं मूल्याङ्कनस्य क्षमतापि आगच्छेत्। द्वितीयः पक्षः वर्तते भावात्मकपक्षः। भावात्मकोद्देश्यानां निर्धारणप्रसङ्गे अस्माभिः अवधेयं यत् ग्रहणात्मक अंशानाम् उल्लेखः भावात्मकक्षेत्रेषु भवेत्। ग्रहणात्मकोद्देश्यानि इत्युक्ते अत्र अनुभूत्याधारितं वर्तते। ग्रहणात्मकम् अनुभूति अर्थात् यथा संवेदना वर्तते, शब्दानां श्रवणमात्रेण प्रयोगमात्रेण च कार्यस्य सिद्धिः न भवति। उदाहरणार्थम् एकः लघुबालकः वर्तते, सः कियत् सुन्दरं यावती क्षमता तस्मिन् वर्तते तावतीं प्रयुज्य सः सम्यक् एकं सुन्दरं चित्रं निर्माति, किन्तु अध्यापकाः प्रायशः संवेदनहीनाः दृश्यन्ते। ते तत्र इतस्ततः लेखनीं चालयन्ति, किं भो किं कृतम्, एतत् सम्यक् नास्ति। तर्हि भावात्मक पक्षाणां निर्धारण प्रसंगे ग्रहणात्मक विषयाः समागच्छेयुः। अस्माभिः अस्मत्सु संवेदना भवेत्, अस्माभिः विचारणीयं यत् अयं छात्रः किमर्थं पुनः यावती क्षमता तस्मिन् वर्तते तावतीं प्रयुज्य सः सम्यक् एकं चित्रं निर्मीय आनीतवान्। अतः तस्य वस्तुतः अस्माभिः तस्मै छात्राय प्रोत्साहनं दातव्यं, न तु तस्य भर्त्सना करणीया। अपरत्र द्वितीयः अनुक्रिया। भावात्मक पक्षे अनुक्रिया संश्लिष्टा भवति। छात्राः भवन्तं दृष्ट्वा एव अनुकुर्वन्ति, भवतां कार्यपद्धतिं, भवतां वाक्यप्रयोगशैलीं, भवतां मुखाकृतिम् इत्यादिकं सम्पूर्णं दृष्ट्वा एव अनुक्रियां कुर्वन्ति। अतः एते अंशाः अत्र समागच्छेयुः। पुनः अनुमूल्यम्। अनुमूल्यं कस्यापि विषयस्य वस्तुतः या परिस्थितिः वर्तते, विषयस्य यावत् मूल्यं वर्तते, समाजस्य परिस्थितेश्च अनुकूलं मूल्यनिर्धारणं क्रियते। तद्विषये अपि छात्राणाम् अवधानं गच्छेत्। पुनः विचारः। भावात्मक पक्षे विचाराः अपि समागच्छन्ति। विचाराः अर्थात् विचाराः संवेदनहीनाः न भवेयुः। आवश्यकतानुसारं बालाः परस्परं मनोरञ्जनार्थम् एकः द्वितीयं प्रति किमपि वदति, किन्तु तदनुकूला एव भावना न समागच्छेत् तस्य मनसि। यथा बालकं भो अयं तु अधुना वस्त्रम् एतस्य मलिनं वर्तते, एतावत् तु परिमितं, कदाचित् स्मितमुखेन हासनिमित्तं वदति चेत्, किन्तु तादृशी एव भावना, तादृशः विचारः तस्य मनसि न समागच्छेत् यत् अयं मलिनः, अयं जनः, एतस्य प्रजातिः मलिना इत्यादृशः विषयः न समागच्छेयुः। अतः ते अंशाः अवधेयाः। पुनः व्यवस्थापनं। कार्यव्यवस्थापन इत्यादिकं कार्यस्य व्यवस्थापनं, परिस्थितेः व्यवस्थापनम् इत्येते अंशाः भावात्मकपक्षे समागच्छन्ति। पुनः चरित्रनिर्माणार्थम् अपि ये अंशाः भवन्ति, यथा सुभाषितांशानां न केवलं प्रयोगः अपि तु आचरणं स्वयम् इत्यादिकं सम्पूर्णमपि अस्मिन् समागच्छति। अपरत्र तृतीयः पक्षः वर्तते क्रियात्मकपक्षः। क्रियात्मके पक्षे वस्तुतः अस्माभिः यथा उक्तं प्रयोगात्मकविषयाः समागच्छन्ति, उद्दीपनं समागच्छति। सर्वप्रथम उद्दीपनं किं भवति, कस्मिंश्चित् विषयं प्रति, घटनां प्रति मानवस्य आन्तरिकस्थितिः समर्पणभावेन कार्यं कर्तुं सः प्रयासं कुर्यात्, तादृशः सः उद्दीप्तः भवेत्। पुनः क्रियान्वितिः समागच्छति। क्रियान्वितिः कार्यकुशलता क्रियान्वितिः भवति। न केवलं श्रुत्वा इतस्ततः अनेन करणेन शृणुयात्, अनेन पुनः निष्कासयेत्, तथा न, क्रियान्वितिमपि कुर्यात्, तादृशी प्रेरणा दातव्या। पुनः नियन्त्रणं भवेत्। मनोगत्यात्मक पक्ष अत एव अत्र द्विधा अस्माभिः अभिरुच्यात्मकोद्देश्यानि अत्र निर्धार्यन्ते। नियन्त्रणं भवेत्, कार्यं कीदृशं, कस्मिन् परिस्थितौ कियत् परिमितं, किं च करणीयम् इत्यादिकं सम्पूर्णं स्पष्टं भवेत्। पुनः समायोजन सामर्थ्यमपि क्रियात्मक पक्षे समागच्छति। समायोजन सामर्थ्यम् इत्युक्ते समाजस्य सर्वेपि नागरिकाः
समानाः न सन्ति, सर्वेषां कार्यपद्धतिः समाना न वर्तते, सर्वेषाम् आचरणव्यवहाराः समानाः न सन्ति, किन्तु अस्माभिः सर्वैरपि एकस्मिन्नेव समूहे स्थातव्यम्, अस्मिन्नेव समाजे स्थातव्यम्। अतः समायोजनस्य प्रकृतिः भवेदेव। पुनः स्वाभाविकरणं, वस्तुस्थितिः यथा भवति तथा मानवानां बालकस्य परिस्थितौ तस्य मुखाकृतौ अपि परिवर्तनं भवेत्। पुनः स्वभावस्य संवर्धनम्, इत्येते स्वभावस्य संवर्धनम् अर्थात् मानवेभ्यः बालकेभ्यः बालकानां तादृशस्य स्वभावस्य संवर्धनं, ये स्वभावाः ये व्यवहाराः तस्य स्वागतयोग्याः सन्ति, समाजस्य कृते उपकारयोग्याः सन्ति, तेषां संवर्धनमपि करणीयम्। तर्हि अस्माभिः यदा उद्देश्यानां निर्धारणं क्रियते चेत् ज्ञानात्मकपक्षाणां निर्धारणे एते अंशाः ध्यातव्याः, पुनः भावात्मकपक्षाणां निर्धारणे एते अंशाः ध्यातव्याः, पुनः क्रियात्मक अंशानां निर्धारणे एते अंशाः ध्यातव्याः। एतेषाम् अंशानाम् आधारेणैव यदि शिक्षणस्य उद्देश्यानि निर्धार्यन्ते चेत् नूनमेव छात्रस्य अधिगमः सम्यक् भवेत्, पुनः समाजस्य हितनिमित्तं तस्य अधिगमः भविष्यति, अग्रे समाजाय योग्यः नागरिकः मिलिष्यत्येव इति अस्माभिः वक्तुं शक्यते। वस्तुतः मया न ब्लूम् महोदयेन एतेषाम् उद्देश्यानां निर्धारणं कृतं वर्तते। एतानि उद्देश्यानि एतेषु अंशेषु विचार्य सम्यक् अस्माभिः प्रयोगः करणीयः। पुनः अस्मिन् अन्वितौ एव अग्रिमः विषयः वर्तते शिक्षणस्य स्तराः। अस्माभिः पूर्वमपि बहुधा चर्चा कृता वर्तते। सामान्यतः अत्र केवलम् औपचारिकरीत्या स्थापितं यथा पाठ्यक्रमे वर्तते, संक्षिप्तरीत्या एव परिचर्चां कुर्मः। यदि अस्पष्टता वर्तते चेत् भवद्भिः ज्ञापयिष्यते चेत् नूनमेव इतोपि पुनः चर्चा करिष्यते। किन्तु सामान्यतः वयं जानीमः, स्मृतिस्तरः सामान्यतः केवलं श्रुत्वा शब्दानां श्रवणमात्रेण स्मृतौ संस्थापनस्य यः स्तरः वर्तते सः स्तरः स्मृतिस्तरः वर्तते। प्राथमिककक्षायाम् अध्यापनं यद् भवति पूर्वप्राथमिककक्षासु प्राथमिककक्षासु तदध्यापनं स्मृतिस्तरीयम् अध्यापनं वर्तते, तत् शिक्षणं स्मृतिस्तरीयं शिक्षणं वर्तते। यतोहि छात्राः केवलं शब्दान् श्रुत्वा स्मरन्ति, तस्य आशयः कः, प्रयोगः कः इति न जानन्ति। चिड़िया उड़ उड़ जाती है, गीत मजे की गाती, केवलं श्रुत्वा ते एतेषाम् अंशानाम् एतेषां शब्दानां स्मृतौ संस्थापनं कुर्वन्ति, केवलम् एतेषां शब्दानां स्मरणं कुर्वन्ति, अर्थस्य आवश्यकता एव न भवति। अतः प्राथमिक पूर्व प्राथमिक स्तरस्य शिक्षणं स्मृतिस्तरीयं शिक्षणम्। अपरत्र माध्यमिक स्तरीयं शिक्षणं बोधस्तरीयं शिक्षणं भवति। अत्र अवबोधं कुर्वन्ति छात्राः, एकैकस्य शब्दस्य अंशस्य प्रयोगः कथं करणीयः, कुत्र करणीयः, कया रीत्या करणीयः, कस्मिन् प्रसङ्गे करणीयः इत्येते अंशाः स्पष्टाः भवेयुः। अतः माध्यमिकस्तरीयस्य उच्चमाध्यमिकस्तरीयस्य च शिक्षणं प्रायशः बोधस्तरीयं शिक्षणं भवति। अस्मिन् स्तरे बोधस्तरात्मकः विषयाः, बोधस्तरात्मकाः विषयाः सम्प्रेषणीयाः, ज्ञापनीयाः सर्वेपि अंशाः। पुनः उच्चस्तरस्य यत् शिक्षणं भवति तत् चिन्तनस्तरीयं शिक्षणं भवति। सर्वेषां छात्राणां विचाराः सङ्ग्रहणीयाः अध्ययनाध्यापने। पुनः समाजस्य आवश्यकता अपि ज्ञातव्या, आवश्यकतां ज्ञात्वा छात्राणां विचारान् सङ्गृह्य अध्यापनं करणीयम्। अस्मिन् स्तरे छात्राणां वस्तुतः विचारशक्तिः सृजनात्मिका भवति। तेषु यद्यपि सृजनात्मिका शक्तिः आरम्भतः न भवति तथा न वक्तुं शक्यते, भवति तु, किन्तु चिन्तनस्तरे ते प्रयोगे समर्थाः भवन्ति, दृढता आयाति। अतः उच्चस्तरीयं यत् शिक्षणं भवति तद् शिक्षणं चिन्तनस्तरीयं शिक्षणं भवति इति अस्माभिः ज्ञेयम्। इत्थम् अस्माभिः अद्य शिक्षणोद्देश्यानां विषये पुनः शिक्षणस्य स्तराणां विषये परिचर्चा कृता। भवतां यदि कांश्चन जिज्ञासाः भवन्ति चेत् भवन्तः विलिख्य सूचयन्तु। अग्रिमसन्दर्भे पुनः अस्माभिः तन्निमित्तं चर्चा करिष्यते। अद्यतन गृहकार्यं वर्तते यत् भवन्तः वस्तुतः उद्देश्यानां निर्धारणे अद्य यावत् समर्थाः भवेयुः इति विश्वसिमि। तर्हि भवद्भिः एकैकस्य विषयस्य अथवा भवतां यथा भवतां ग्रामस्य विषये भवद्भिः अध्यापनीयम् आसीत्,
विविध प्रसङ्गेषु अस्माभिः परिचर्चा कृता। भवन्तः प्रश्नाः निर्माय अपि प्रेषितवन्तः। अद्य भवन्तः भवतां ग्रामस्य महत्त्वविषये पाठयन्ति चेत् ज्ञानात्मकोद्देश्यानि द्विविधानि भवेयुः। उद्देश्यद्वयं ज्ञानात्मकम्, उद्देश्यद्वयम् अवबोधात्मकं, पुनः उद्देश्यद्वयम् अभिरुच्यात्मकम्, उद्देश्यद्वयम् अभिवृत्त्यात्मकम्। अष्ट उद्देश्यानि विलिख्य केवलम् अष्टपङ्क्तौ एव भवेयुः, बहु दीर्घतमानि न भवेयुः। भवन्तः मेल माध्यमेन प्रेषयिष्यन्ति। अस्तु, तावत् सर्वेभ्यः धन्यवादाः। पुनः अग्रिमकालांशे मिलामः।